नारायणीयम् दशकम् 28 श्री महालक्ष्मी तिरु अवतारम् सर्वत्र गोविंदनाम संगीर्तनम् गोविंदा गोविंदा करलं तरलानलं पुरस्ताद् जलधेरुद्विजकालकालकूटम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथत्सुसुरासुरेषु जाता सुरभिस्तामृषिशून्यधाश्रधामन् हयरत्नमभूतधेभरत्नम् त्युदरुश्चाप्सरसस्सुरेषु तानि जगदीश भवत्परा तदानी कमनीया कमला बभूव देवी अमलामवलोक्ययां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि तत्त हृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यदारीत् सकलो बहृताभिशेषनीयैः उषयस्तां श्रुतिकीर्भिरप्यषिञ्चन् अभिषेकजलानुपादिमुक्थ त्वदपाङ्कैरवभूषिताङ्कवल्ली मणिकुण्डलपीतचेलहार प्रमुखैस्तामरादयोन्वभूषन् वरणस्रजमातभृङ्गनादां तदतीशा कुचकुम्भमन्तयाना पदशिञ्चितमञ्जुनूपुरात्वां कलिदव्रीळविलासमाससाद गिरीशद्रिहिणादि सर्वदेवान् गुणभ्वाजाप्यविमुक्तदोषलेशान् अवमृष्य सदैव सर्वरं ये निगिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिदैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अधिमोहनविभ्रमा तदानी मदयन्ती खलु वारुणी निरागात् तमसपदवीमदास्त्वमेनाम् अधिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन्कराभ्याम् अखिलार्तिं हरमारुतालयेश सर्वत्र गोविन्दनाम संगीर्तनं गोविन्दा गोविन्दा।